उमासहस्रं तृतीयस्तबकम्। शुभ्रस्मितलेशो मातुर्मरुतां नः अन्तस्तिमिराणाम् अन्तं विदधातु। आद्यौ भुवनानां मातापितरौ तौ देवासुरमर्त्यैर्वन्द्यावविनिन्द्यौ। भ्रूते पृथगेकस्तौ विग्रहवन्तौ आहैकशरीरं द्वन्द्वं कविरन्यः। शक्तिं तनुशून्यम् ईशं च पुमांसं भक्तिप्रमदायां सन्देहयुतोऽन्यः। ईशं च तमेके सन्मात्रमुशन्ति ब्रह्मैकमथान्ये गायन्ति न शक्तिं। केचित्तनुहीनं प्रज्ञायुतमीशं शक्तिं विदुरस्य प्रज्ञामविकुण्ठाम्। उक्तदतस्तैः केचित् पुनराहुः मायातनुबन्धं नाथस्य न शक्तेः। नित्यं सशरीरौ येषां पितरौ तौ एकोऽप्युथवातान् प्रत्याह निसर्गः। मातापितरौ यत्तावेकशरीरौ चित्रप्रथनार्था सा काचन लीला। सन्मात्रकथानां कार्ये मनुजादौ धीस्वान्त्यविकासः स्यात्कारणहीनः। अद्वैतिभिरन्या माया आश्रयणीया शक्तेरतिरिक्ता सा किमु वादैः। न स्यात् पृथगात्मा शक्तेः किमुपाधेः चक्षुश्रितचित्तेर्विश्वाकृतिता वा। एकान्तविदेहौ तौ चेदुति सूक्ष्मौ लीलातनुबन्धाशक्तावभिधेयौ। भक्तानुगृह्णन् दिव्याद्भुतलीलः तद्विग्रहबन्धो बोध्योलसदर्थः। स्त्रीत्वं यदि नेष्टं पुंस्त्वं कुत इष्टं नावा किमु नारी न स्यादनुमेया। तस्मात् पितरौ तौ वाच्यो मतिमन्तौ सूक्ष्मावपि भूयो लीलातनुमन्तौ। नास्मत्तनुवत्ते शक्तीश्वरमूर्ति एकामृतरूपा त्वन्या प्रणवात्मा। दिव्यं घनतेजः कुर्वध्वनिमन्तः सम्पश्यदशेषं मूर्तिः प्रणवात्मा। दिव्यो घनसोमः स्यन्दन् रसमन्तः भुञ्जन् भुवनौघं पीयूषशरीरं। बोधो नवलम्बो दिव्यं खलु तेजः मोदः परिशुद्धो दिव्यः खलु सोमः। सोमांशमहोंशौ यातो घनभावं पित्रोर्भुवनानां सङ्कल्पमहिम्ना। आराधयसीशं तं चिन्मयकायम् आनन्दमयाङ्गी त्वं देवि किलेयं। दिव्यं तव कायं दिव्ये तव वस्त्रे दिव्यानि तवाम्बा स्वर्णाभरणानि। यद्देवि विलोक्यासि अप्राकृतकाया युक्तिः समतीता सेयं तव माया। नव्यास्तनुमध्याः प्रज्ञां तनुमध्यां विद्वत्सदसीमाः सम्यक् प्रथयन्तु। इति श्री भगवान् महर्षि रमणान्ते वासिनो वासिष्ठस्य सिंहसूनोः गणपते कृत उमासहस्रे तृतीयस्तबकः।